अथ सप्तमोऽध्यायः चण्ड ध्यानम्। ॐ ध्यायेयं दत्नपीठे सुखकलपठितं सिन्वतीं श्यामलाङ्गीं न्यस्तैकाङ्गीं सरोजे शशिसकलधरां वल्लकीं वादयन्तीं काफलाराबद्धमालां नियमितविलसत् चोलिकां रक्तवस्त्रां मातङ्गीं सङ्गपात्रां मधुमदां चित्रकोद्दासिबालाम्। ॐ ऋषिरुवाच आज्ञप्तास्ते ततो दैत्या चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेत यैरभ्युद्यतायुधाः दद्दुषुस्ते ततो देवीम् ईषद्दासां व्यवस्थितां सिंहस्योऽपि शैलेन्द्र श्रीमगति काञ्चने स्वातां समादातुम् उद्यमं चक्रुद्यताः आकृष्टता फासिधराः कथान्येतत् समीपगाः ततः कोपं सकारोचैः आतालरीं प्रति कोपेन चास्यावदनं मषीवर्णमभूत् तदा युकुटिकुटिलात्तस्य ललाटफलकृतं कालीकरालवदना मुनिप्रान्ता सिद्धाक्षिणी विचित्रखड्गाङ्गधरा वरमाला विभूषणा दीपिचर्मपरिधाना पुष्पमांसातिभैरवा अतिविस्तारवदना दिग्बालनभीषणा निमग्नारक्तनयना नादापूरितदिग्मुखा सा वेगेनाभिपतिता यातयन्ती महास्रान् सैन्ये तत्र सुरारीणाम् अवक्षयत तद्बलम् पास्तिग्राहां कुशग्राही योगघण्टा समन्वितान् समादायैकहस्तेन मुखे शिक्षेपवारणान् तथैव योगं सुरगै रतं सारथिना सव निश्चित्य वक्ते दशनैः सर्वयन्त्यतिभैरवम् एकं जग्राहकेशेषु ग्रीवायामत चापरम् पादेनाक्रम्य चैवन्यम् उरसान्यमपोतयत् तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथाश्रैः मुखेन जग्रादर्शात् दशनैर्मतितान्यपि बलिनां सर्वम् असुराणां दुरात्मनान् आवश्यक्षान्यान् अन्यान् सातारयत् तथा असुनानि तथा केचित् तत्त्वाङ्गताडिताः जग्मुर्विनाशमसुरा दन्ताग्रादिहतास्तथा कनेन तद्बलं सर्वम् असुराणाम् उपासितम् दृष्ट्वा छन्दो विदुद्राव तां कालीमतिभीषणाम् परवर्षैर्महाभीमैः भीमाक्षीं तां महास्रव साधयामस चक्रश्च मुण्डक्षिप्तैः तानि चक्राणि अनेकानि विषमानानि तन्मुखम् बभूत्कटार्कबिम्बानि तु बहूनि घृणोदरम् ततो दरासातिरुषा भीमं भैरवनादिनी कालीकरालवक्त्रान्तर् दुर्दर्श दशनोज्ज्वला उत्थाय च महासिंहं देवी चण्डमदावत गृहीत्वा चास्य केशेषु शिरस्सेनाशिनाक्षिणत् अत मुण्डोऽभ्यधावत्तां दृष्ट्वा चण्डं निपातितं तमस्य पातयद्भूमौ सा खड्गादिहतं दृशा अथ शेषं ततः सैन्यं दृष्ट्वा चण्डं निपातितं मुण्डं च सुमहावीर्यं दिशो भेदे भयात्रं शिरश्चण्डस्य काली च गृहीत्वा मुण्डमेव च प्रसन्दत्तासं विश्वमद्येत्य चण्डिकाम् मया तवात्रोपहृतौ चण्डमुण्डौ महापशु युद्धयज्ञे स्वयं शुम्भं विषुमं च हनिष्यसि ऋषिर्वाच तावानीतौ ततो दृष्ट्वा चण्डमुण्डौ महासुरौ उवाच कालीं कल्याणी ललितं चण्डिकावचत यस्मात् चण्डं च मुण्डं च गृहीत्वा समुपागता चामुण्डेति ततो लोके चाता देवी भविष्यसि। ॐ जय जय श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये चण्डमुण्डवधो नाम सप्तमोऽध्यायः। सर्वं जगदम्बार्पणं विदवस्तु।